नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथा काव्यस्य पंचदशकथायाः विषये आलोचनां करिष्यामः। एतस्याः पंचदशलघुकथायाः शीर्षकस्य नाम भवति सज्जन दुर्जन राजन्। तर्हि आगच्छन्तु तस्य विषये वयम् आलोचनां कुर्मः। कश्चन साधुः आसीत्। स एकदा स्नातुं नदीकूलम् अगच्छत्। यदा जले प्राविशत् तदा दृष्टवान् यत् एकाः वृश्चिकाः जले प्लवते। साधोः मनसि दया आगता। अतः स साधुः निश्चितवान् यत् एतं वृश्चिकम् अहं रक्षिष्यामि, नो चेत् स जले निमग्नो भवेत् इति। साधुः जले प्लवमानं वृश्चिकं हस्तेन उत्थाय आनयत्। आनयनावसरे वृश्चिकाः साधोः हस्तं दशितवान्। साधुः वेदनाम् अन्वभूत्। तत्क्षणे वृश्चिकाः साधोः हस्तम् इत्युक्ते हस्तात् पुनः नदीजले पतितवान्। पुनः साधुः तमेव वृश्चिकं हस्तेन आनयामास। तथैव पुनः वृश्चिकाः साधोः हस्तम् अदंसत्। वृश्चिकस्य स्वभावस्तु दंशनमेव खलु। अत्रान्तरे कश्चन राजा अश्वम् आरुह्य तस्याः नदीकूलं प्रति आगमत्। अश्वः पिपासामन्वभूत्। अतः राजा अचिन्तयत् यत् नदीकूलं गत्वा अश्वं जलं पाययिष्यामि इति। राजा अश्वादवतीर्य यदा नदीकूलं प्रत्यागच्छत् तदा राज्ञः दृष्टिः साधौ पतिता। स साधुं नमस्कृतवान्। साधुः वृश्चिकं वारं वारं जलाद्रक्षयत्। वृश्चिकाः पौनपुन्येन साधुम् अदंसत्। एतत् सर्वं दृष्ट्वा राजा आश्चर्यमन्वभूत्। तदनु राजा साधुम् अपृच्छत्, भोः महात्मन्, भवानेक विचित्रः जनः भवति। अयं क्षुद्रः वृश्चिकाः भवन्तं दंसति, किन्तु भवन्तः तमेव
रक्षितुं चेष्टन्ते इति। साधुः हसित्वा अवदत् यत् यदि अयं क्षुद्रः वृश्चिकः स्वस्वभावं न त्यजति तर्हि अहं कथं स्वधर्मं त्यक्ष्यामि। अस्य धर्मस्तु दंशनमेव, मम धर्म तु रक्षणम् इति। एतद्दुक्त्वा साधुः वृश्चिकं जलाद् आनयामाश। वृश्चिकः पुनः दशितवान्। राजा एतद्दृष्ट्वा असहमानोऽभूत्। अतः राजा वृश्चिकं जलादानीय स्वपादाभ्यां प्रक्षेप्य अमारयत्। एतद्दृष्ट्वा साधुः अवोचत्, हे राजन्, त्वं किम् अकरोः? त्वं किमर्थं वृश्चिकं मारितवान् इति। राजा उदतरयत्, भोः साधो, यदि युवाम् इत्युक्ते साधुवृश्चिकौ स्वधर्मं न त्यजतः तर्हि अहं कथं स्वधर्मं जहामि। वृश्चिकस्य धर्मः दंशनं भवति, साधोः धर्मः रक्षणं भवति। मम इत्युक्ते राज्ञः क्षत्रियस्य धर्मः आततायिनां विनाशकरणं भवति। अस्मात् अहम् आततायिनम् एव अमारयम्। शिक्षा अस्मात् शिक्ष्यते। अहिंसायाः अर्थः सर्वेषां कृते समानो न भवति। साधुः स्वस्य साधुधर्मम् आचरितवान्। राजा राजनीतेः धर्मं न्यभालयत् इति कृत्वा अहिंसा धर्मम् अहं पालितवान्। अद्य एतावत् पर्यन्तं वयं पञ्चदशकथायाः विषये आलोकपातं कृतवन्तः। श्वः षोडशकथायाः विषये आलोचनां करिष्यामः। सर्वेभ्यः धन्यवादाः। नमो नमः।